पौर्णमास्यायां पौर्णमासी प्रयोगे त्रयः प्रधानयागाः इति पर्यन्तम् अस्माभिः पठितम्। इतः परं मध्ये काचन शङ्का समाधानम्। अत्र एवं क्रमः अस्ति। उत्पत्त्यपूर्वकल्पनम् उक्तम्। उत्पत्त्यपूर्वकल्पनम् उक्त्वा दर्शपूर्णमासप्रकरणे उत्पत्त्यपूर्वे कश्चन विशेषः वर्तते इति आरब्धम्। उत्पत्त्यपूर्वस्य परमापूर्वं प्रति साधनत्वम् उक्तमासीत् एतावत्पर्यन्तं। न स्मर्यते वा? किमित्युक्तौ अत्र पश्यतु, उत्पत्त्यपूर्वम् इति किञ्चित् अपूर्वम् अस्ति इति अङ्गीकर्तव्यम् इति आगतं। किमर्थम् उत्पत्त्यपूर्वम् इति किञ्चित् अङ्गीकर्तव्यम्? किमर्थम् इत्युक्तौ प्रधानयागस्य फलस्य च कार्यकारणभावः सम्यक् नास्ति किल इति शङ्का। कार्यकारणभावः नाम फलं स्वर्गादिकं यागः इति अनयोः साधनं यागः इत्यनयोः कार्यकारणभावे काचन अनुपपत्तिः शङ्किता। किमर्थं? कार्यनियतपूर्ववृत्ति खलु कारणं। कार्यं स्वर्गादिः यदा कदाचित् भवति, कारणं यागः तद् इदानीं क्रियते। कार्य अव्यवहितपूर्वक्षणे कारणेन भवितव्यम् इति खलु शङ्का कृता। कार्योत्पत्ति अव्यवहितप्राक्षणे कारणेन भवितव्यम् इति अस्ति। कुतः? तथैव लोके कार्यकारणभावापन्नयोः द्वयोः स्थितिः दृश्यते। पटः उत्पादनीयश्चेत् पटोत्पत्तिपूर्वक्षणे तन्तुभिः भवितव्यम्। तन्तवः इदानीं सन्ति, अग्रिमवत्सरे पटस्य उत्पत्तिर्भवति इति नास्ति। पटोत्पत्तिकाले इत्युक्ते पटोत्पत्तिपूर्वक्षणे कपालद्वयम् इदानीम् उत्पादितं। घट उत्पादनम् अनन्तरं श्वः परश्वः वा कुर्मः इति चेत् भवति न भवति। अतः कार्योत्पत्तिप्राक्षणे कारणेन भवितव्यं, किन्तु कार्यं यागः न, कार्यं स्वर्गः, कारणं यागः। स्वर्गः तावत् यदा कदाचित् भविष्यति, कारणं यागः इदानीमेव जीवनदशायां क्रियते। अवगतं वा? जीवनदशायामपि सर्वदा अन्तिमपर्यन्तं करोति वा न ज्ञायते, किन्तु कर्तव्यमिति अस्ति। अस्तु, तर्हि कार्यकारणयोः किम् अस्ति? अनुपपत्तिरस्ति। कार्यकारणभावे एव अनुपपत्तिः। कथम्? इदानीं यागः क्रियते, यागसमाप्ति अनन्तरम् अग्रिमक्षणे स्वर्गः भवति इति उच्यते चेत् कश्चन यागं करोति वा? न करोति, कोऽपि न करोति। यागं समाप्य अग्रिमक्षणे स्वर्गप्राप्तिः। महान् वृद्धः चेदपि प्रपौत्रस्य उपनयनं दृष्ट्वा गच्छामि इत्येव वदति। झटिति स्वर्गप्राप्तिम् इच्छति। तथा न विवक्षितमपि इत्यादिकम् अनन्तरं चिन्तयामः। तथा न विवक्षितं। यागः इदानीं क्रियते, स्वर्गः अनन्तरं भवति। पूर्वक्षणे कारणं नास्ति किल इति प्रश्नः। तदानीं समाधानं क्रियते, अपूर्वद्वारा यागः साधनम् इति उक्तं। यागः साक्षात् स्वर्गं न जनयति। यागस्य स्वर्गस्य स्वर्गादेः फलस्य च, स्वर्गः इत्येव मास्तु, स्वर्गादिकं सर्वं फलं स्वीकर्तुं शक्यते। स्वर्गादिरूपस्य फलस्य यागस्य च कार्यकारणभावः वेदेन अवगतः। अवगतस्य कार्यकारणभावस्य उपपादनार्थं मध्ये पुण्यम् इति पापम् इति वा, एवमेव अधर्मकार्यस्य दुःखस्य च मध्ये पापम् इति किञ्चित् अपूर्वं। यागादिपुण्यकर्मणः स्वर्गादिरूपस्य सुखादिरूपस्य फलस्य च मध्ये किञ्चित् पुण्यम् इति अपूर्वं च कल्प्यते इति उक्तम्। इदं यागस्य
स्वर्गस्य च मध्ये उत्पत्त्यपूर्वम् इदम् अपूर्वम् इति उच्यते तद् परमापूर्वम् इति अस्य नाम अस्य अपूर्वस्य परमापूर्वम् इति नाम उत्पत्त्यपूर्वम् इति अन्यदेकं कल्पनीयं कुतः यागः सर्वाङ्गसहितः फलं जनयति इति ज्ञातं सर्वाङ्गसहितः यागः फलं जनयति सर्वाङ्गसहितः कथं भवति मिलित्वा अनुष्ठानं न क्रियते किल पूर्वाङ्गं किञ्चित् वर्तते अथवा पूर्वाङ्गानि कानिचन यागः क्रियते पुनः उत्तराङ्गानि कानिचन क्रियन्ते कथं मिलित्वा अनुष्ठानं क्रमेण खलु अनुष्ठानं कर्तव्यम् इति चेत् सत्यं क्रमेणैव अनुष्ठानं तथापि अपूर्वद्वारा साहित्यं सम्पाद्यते इत्युक्तौ पूर्वाङ्गम् उदाहरणार्थं प्रयाजः इति चिन्तयामः प्रयाजयागं कृत्वा तद्यागजन्यं किञ्चित् अपूर्वं यजमानस्य आत्मनि तिष्ठति अनन्तरं प्रधानयागः क्रियते प्रधानयागजन्यः जन्यं किञ्चित् अन्यद् अपूर्वं पुनः यजमानस्य आत्मनि तिष्ठति अनन्तरम् अन्तिम अङ्गम् एवं रीत्या क्रमेण 10 अङ्गानि अपि भवन्ति एकैकस्य अङ्गस्य अनुष्ठानेन एकैकम् अपूर्वम् उत्पद्यते अङ्गजन्यम् अपूर्वं सर्वं प्रधानजन्यस्य अपूर्वस्य उपकारं करोति कुत्र उपकारं करोति प्रधानजन्य उत्पत्त्यपूर्वं परमापूर्वम् उत्पादयितुं योग्यं यथा भवेत् तथा कञ्चन उपकारं करोति इत्येवमस्ति रीतिः अवगतं वा दर्शपूर्णमासप्रकरणे प्रयोगभेदः वर्तते दर्शे नाम पूर्णिमायाम् आरभ्य कश्चन प्रयोगः प्रतिपदि समाप्यते एवं दर्शे कश्चन प्रयोगः आरभ्य अग्रिमदिने सः प्रयोगः समाप्यते इति यत्र वर्तते तत्र दर्शप्रयोगे त्रयः प्रधानयागाः पौर्णमास्याप्रयोगे त्रयः प्रधानयागाः इति प्रधानयागषट्कं वर्तते तर्हि द्वाभ्यां प्रयोगाभ्याम् एकम् अपूर्वं जायते इति वक्तव्यं तत्रैव इदानीं प्रवृत्तं तत्र पौर्णमास्यां त्रयः प्रधानयागाः सन्ति ते च प्रधानयागाः के इति पर्यन्तम् अस्माभिः पठितम् अनन्तरं तत्र तेषां प्रधानयागानाम् एकवचनेन अनुवादः क्रियते एकवचनं बहु त्रयः प्रधानयागाः सन्ति चेत् बहुवचनेन खलु अनुवादः कर्तव्यः किन्तु एकवचनेन एकवचनान्तशब्देन अनुवादः क्रियते य एवं विद्वान् पौर्णमासी यजते इति अस्ति पौर्णमासीम् इति एकवचनं किमर्थम् एकवचनम् इत्युक्तौ समुदायरूपेण अनुवादः इति अस्माभिः चिन्तितं समुदायः नाम इदानीं छात्राः बहवः सन्ति चेदपि छात्रसमुदायः एकः इति वक्तुं शक्यते किल तद्वत् पौर्णमास्यां त्रयः प्रधानयागाः सन्ति चेदपि त्रयाणां प्रधानयागानाम् एकवचनान्तशब्देन अनुवादः क्रियते पौर्णमासी यजते इति एवमस्ति तन्मध्ये अन्या काचन शङ्का ननु यदाग्नेय इति वाक्ये अस्ति वा यदाग्नेयम् इति अस्ति यदाग्नेय इति वाक्ये यागवाचकपदस्य अश्रवणात् यागविधायकत्वं कथम् इति एवमस्ति वाक्यं यदाग्नेयोष्टाकपालो मावास्यायाञ्च पौर्णमास्याञ्च अच्युतो भवति इति अस्ति यजेत इति नास्ति भूधातुः अस्ति आग्नेयः अग्निदेवतासम्बन्धी यागः अथवा अग्निदेवतासम्बन्धी पुरोडाशः अष्टाकपालः अष्टसु कपालेषु संस्कृतः पुरोडाशः अमावास्यायां पौर्णमास्याञ्च अच्युतः अच्युतः नाम तस्य लोपः न भवति दर्शे च पौर्णमास्याञ्च आग्नेययागः अवश्यं भवति तदेव अच्युतः कुतः अन्येषां यागानां च्युतिः सम्भवति कदाचित् कुतः सोमयागः येन न कृतः तेन सान्नाययागः न क्रियते अमावास्यायाम् ऐन्द्रं दध्यमावास्यायाम् इति अस्ति नासोमयाजी सन्नयजी इति सान्नाययागः तस्य नागमिष्यति एवं अन्यदपि अस्ति स
स सोमेन इष्ट्वा अग्निशोमीय एकादशकपालयागः पौर्णमास्यां सः अपि न भवति। एवं रीत्या अन्येषां यागानां कदाचित् भावः अभावः च चिन्त्यते। आग्नेययागस्य तु अवश्यं वर्तते अनुष्ठानम्। अतः अच्युतः, तस्य च्युतिः नास्ति इति कृत्वा आग्नेययागः अच्युतः अच्युतो भवति इति अस्ति। अस्तु, भवति चेत् भवतु कश्चन। तद् कर्तव्यम् इति वा सः यागः इति वा नास्ति किल इति शङ्का। तदेव ननु यदाग्नेय इति वाक्ये यागवाचकपदम् इत्युक्ते यजि धातुः इत्यादिकं नास्ति। कथं यागविधायकत्वम् इति प्रश्नः। मैवम् अग्निः देवता अस्य पुरोडाशस्य इत्यर्थे विहितदेवता तद्धितान्तः आग्नेयशब्दः व्याकरणे एवम् अर्थे विहितः। आग्नेयः इत्युक्तौ अग्निः देवता अस्य इति सास्य देवता इति एकं व्याकरणसूत्रं। सूक्तहविषोः सः तद्धितप्रत्ययः विधीयते। सूक्तं नाम सूक्तं वयं जानीमः किल, पुरुषसूक्तम् इत्यादि तदेव देवताप्रतिपादनपर ऋक्समुदायः सूक्तम् इत्यर्थे उच्यते। देवताप्रतिपादक ऋक्समुदायः सूक्तम् इति शब्देन उच्यते। तर्हि सूक्तार्थे आग्नेयं सूक्तम् आग्नेयी ऋक् इत्यर्थे ऋगर्थेपि आगच्छति तद्धितप्रत्ययः। अग्निः देवता अस्याः ऋचः इत्यर्थे आग्नेयी ऋक् भवति। अवगतं वा? अनन्तरं हविरर्थे च हविः नाम किं? प्रदेयद्रव्यं। हविः नाम प्रदेयद्रव्यम् इत्यर्थः। सामान्यतः अत्र अस्माकं स्मार्थप्रयोगे हविः इति शब्देन अन्नमेव प्रयुज्यते, तथा न। आज्यं हविः, यद्यद् प्रदेयं तत्सर्वं हविः इत्येव उच्यते। अवगतं वा? श्रौते तथैव व्यवहारः। हविः नाम प्रदेयद्रव्यं। तथा च हविरर्थे अपि किमुच्यते? इदानीं पुरोडाशः हविः। अग्निः देवता अस्य पुरोडाशस्य इति पुरोडाशरूपं यद् हविः तस्मिन् अर्थे अपि आग्नेयशब्दः उपयुज्यते। अवगतं वा? इति आग्नेय विहितदेवता तद्धितान्तः आग्नेयशब्दः तस्य सामानाधिकरण्यात्। पुरोडाशबोधकं यत् पदं तेन सामानाधिकरण्यं तस्य बोध्यते। सामानाधिकरण्यं नाम समानविभक्तिकत्वं सामानाधिकरण्यम् इति उच्यते। पश्यतु, अष्टाकपालः इति अस्ति किल वाक्ये, तद्वाक्यम् उत्पत्तिवाक्यं स्मर्तव्यं। यदाग्नेयः अष्टाकपालः इति पूर्वपाठे यद् अस्माभिः पठितं तत् स्मर्तव्यं। तत्र अष्टाकपालः इति अस्ति। तर्हि अष्टाकपालशब्दः कं बोधयति? अष्टसु कपालेषु संस्कृतं पुरोडाशं बोधयति इति कृत्वा अतएव अष्टाकपालशब्देन पुरोडाशः उच्यते। तथा च पुरोडाशबोधकशब्दः अष्टाकपालशब्दः इत्यनयोः सामानाधिकरण्यम् अस्ति। तथा च द्रव्यदेवता, द्रव्यं पुरोडाशः, देवता अग्निः, अनयोः सम्बन्धः अवगतः तदेव उच्यते। पुरोडाशपदसामानाधिकरण्यात् द्रव्यदेवतासम्बन्धः अवगतः। सः नाम द्रव्यदेवतासम्बन्धः यागमन्तरा न संभवति। यागमन्तरा नाम यागं विना किं न संभवति? द्रव्यदेवतासम्बन्धः न संभवति। कुतः? द्रव्यदेवतासम्बन्धस्य यागाद् अन्यत्र क्रियायाम् असम्भवात्, यागातिरिक्तक्रियायां द्रव्यदेवतासम्बन्धः नास्ति इति कृत्वा यागक्रियायामेव सम्बन्धः वाच्यः। कुतः? यागो नाम देवतोद्देशेन द्रव्यत्यागस्य यागरूपत्व अङ्गीकारात्। यागः नाम कः? देवतोद्देशेन द्रव्यत्यागः, अयमेव यागः इति उच्यते। अतः श्रुतद्रव्यदेवतासम्बन्धानुमितः यागः यजेत इति कल्पितेन पदेन विधीयते। किं श्रुतमस्ति? द्रव्यदेवतासम्बन्धः श्रुतः वर्तते। द्रव्यदेवतयोः सम्बन्धः श्रुतः। तथा च श्रुतद्रव्यदेवतासम्बन्ध
अनुमितः तेन अनुमीयते किम् अनेन वाक्येन यागः बोध्यते इति यागः कल्पितेन पदेन यजेत तर्हि अष्टाकपाल आग्नेयेन यजेत इति कल्पितेन पदेन विधीयते तेन किं वाक्यार्थो भवति अग्निदैवत्य नाम अग्निदेवता सम्बन्धी इत्यर्थः पुरोडाशद्रव्यक पुरोडाशः द्रव्यं यस्य यागस्य सः यागः इत्यर्थः अग्निदैवत्य पुरोडाशद्रव्यक अमावास्या तदेव अमावास्यायां च पौर्णमास्यां च अच्युतो भवति इति अस्ति किल अमावास्यादि आदिशब्देन पौर्णमासी स्वीकर्तव्या अमावास्यादि कालकर्तव्ययागेन इष्टं भावयेत् कुतः इष्टं किम् इति न उक्तं पौर्णमास्यां च अच्युतो भवति स्वर्गकामः इत्यादि किमपि नास्ति किल अतः इष्टं भावयेदिति सामान्यरूपेण इष्टं स्वीक्रियते तदिष्टं किम् इति अनन्तरं पश्यामः एवं यत्र यत्र द्रव्यदेवतासम्बन्धमात्रं श्रूयते बहुत्र यजेत इति न भवति सौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः इति अस्ति तत्र सौर्यं चरुं निर्वपेत् इति अस्ति निर्वापः नाम पृथक्करणं निर्वापः नाम एकस्मात् बृहतः पात्रात् द्रव्यस्य पृथक्करणं द्विवारं त्रिवारं यावत् विहितं तावत् पृथक्करणं निर्वापः इति शब्देन उच्यते तत्र सूर्यदेवता चरुद्रव्यसम्बन्ध अनुमितः सूर्यदेवता एवं चरुद्रव्यम् इत्यनयोः सम्बन्धः ज्ञायते तथा च यागः विधीयते तेन वाक्येनापि निर्वपेदिति अस्ति किन्तु यागविधायकं वाक्यम् एतत् इति तत्र स्वीकर्तव्यम् इति न कश्चित् दोषः तथा च यजि धातुः नास्ति चेदपि यागः एवं रीत्या नाम कया रीत्या द्रव्यदेवतासम्बन्धश्रवणबलात् यागः कल्पितेन यजिधातुना विधातव्यः इति न कश्चित् दोषः अवगतं वा द्रव्यदेवतासम्बन्धश्रवणमात्रेण यागः अस्ति इति अस्माभिः स्वीकर्तव्यम् अनन्तरं ननु उपांशुयाजवाक्ये यजेः श्रवणे अपि विधिप्रत्ययलिङ्गादेः अभावात् कथं विधायकत्वम् इति चेत् अत्र लिङ् प्रत्ययः विधिलिङ्लकारः यजेत इति भवति चेत् सम्यक् स्वर्गकामो यजेत इति बहुत्र भवति यजेत इति शब्दः नास्ति यजति इति अस्ति विधि लिङ्लकारः अस्ति चेदेव विधिः इति ज्ञातुं शक्यते उपांशयाजमन्तरा यजति इति अस्ति कश्चन यजति यजतु मम कृते विधिर्वासः इति कश्चन प्रश्नं कुर्यात् उपांशयाजमन्तरा यजति इत्युक्तौ कश्चन यजति यागं करोति इत्यर्थः खलु सामान्यतः एवमेव भाति अयं प्रश्नः यदाग्नेयवाक्येपि कर्तुं शक्यते कुतः पौर्णमास्यां चाच्युतो भवति इत्येव अस्ति भवेदिति नास्ति विधिलिङ्लकारः तत्रापि कर्तुं शक्यते किन्तु तत्र द्रव्यदेवतासम्बन्धः श्रुतः उपांशयाजमन्तरा यजति इत्यत्र तदपि न श्रुतम् अतः अन्यद् उदाहरणं स्वीकृत्य प्रश्नः कृतः अयं प्रश्नः तत्रापि अस्त्येव तर्हि कथं विधिः इति चेत् मैवं यजति इत्यस्य यजेत इति विपरिणामेन विधायकत्वं यजति इत्यस्यैव यजेत इति विपरिणामः नाम विभक्ति नाम तिङपि विभक्तिरेव सुप्तिङौ विभक्तिसंज्ञस्थः इति अस्ति परिवर्तनं कृत्वा विधिप्रत्ययः लक्षणया स्वीकर्तव्यः एवं व्रीहीन् प्रोक्षति समिधो यजति इत्यादौ अपि बहुत्र व्रीहीन् प्रोक्षति इत्यस्ति समिधो यजति वसन्तमेव एवमेव अस्ति यजति इति पञ्चप्रयाजानां विधिवाक्यानि यजति इति अस्ति यजेत इति वाक्यस्य तात्पर्यं लिङ् प्रत्ययः लक्षणया तत्र स्वीकर्तव्यम् इत्यादौ अपि विपरिणामः बोध्यः नाम लिङ् नाम लकारस्य विपरिणामः बोध्यः केचित्तु यजति इत्यस्य पञ्चमलकारत्व अङ्गीकारा विधायकत्वसम्भवः इत्याहुः केचन पञ्चमलकारः वर्तते यजति इत्यत्र पञ्चमः कः लकारः लेट् लकारः लेट् लकारस्य रूपनिष्पत्त्यादिकं वयं न पठामः दशलकाराणां मध्ये आशीर्लिङ्ग् योजयामः न तु लेट् लकारः लिङ् एव द्विविधः खलु लट् वर्तमाने इत्यादि
तत्र लेट् लकारे लेट् लकारस्य विधिः अर्थः यथा लोट् लकारस्यापि विधिरेव अर्थः भवतु भवतात् इत्यादिकं पठामः किल तत्रापि विधिरेव अर्थः लेट् लोट् विधिलिङ् अनन्तरं तव्यप्रत्ययः अनियर् प्रत्ययः इत्येतेषां विधिः अर्थः अवगतं वा भवता इदं द्रष्टव्यम् इति उच्यते चेत् भवान् पश्यतु इति अर्थः तत्र विधिः एव अर्थः अनियरपि दर्शनीयः एवं रीत्या द्रष्टव्यः एवं रीत्या अनियर् सर्वेषां विधिः अर्थः तथा च लिङ् इति उपलक्षणं लेट् लकारः तत्र वर्तते लेट् लकारस्य रूपं लट् लकारसदृशं रूपम् अवगतं वा लेट् लकारस्य रूपे भेदः तथा न दृश्यते इति कृत्वा लकारः अन्यः इति नास्ति इति न लकारः स एव यजति इत्युक्तौ विधिलिङ्गलकारः अस्ति यथा शब्देषु अपि रामाभ्याम् इति तृतीयाद्विवचने चतुर्थीद्विवचने पञ्चमीद्विवचने च रामेण रामाभ्यां रामाय रामाभ्यां रामात् रामाभ्यां रूपं समानं किन्तु अर्थः परिवर्तते किल तद्वत् यजति इति समिधो यजति तनूनपातं यजति इडो यजति एवं रीत्या क्रमेण भवति यद्यपि तथापि किं भवति लेट् लकारः तत्र वर्तते लेट् लकारः इति कृत्वा समिधो यजेत इत्येव अर्थः वस्तुतः समिद्यागेन इष्टं भावयेत् इत्येव तत्र अर्थः केचित् यजति इत्यस्य पञ्चमलकारत्व अङ्गीकारात् पञ्चमलकारः लेट् लकारः पञ्चमलकारश्च कथं लेट् लकारः इति काचन प्रक्रिया उच्यते नाम लट् लकाराः 10 सन्ति किल दशानां लकाराणां मध्ये टकारः इत् केषाञ्चित् लकाराणाम् अन्येषां केषाञ्चित् लकाराणां ङकारः इत् भवति टित् ङित् इति रीत्या लकाराणां भेदः अन्यः इत् न भवति लकारेषु लट् लेट् लोट् एवं रीत्या एवं लङ् लृङ् इत्यादि टकारः वा ङकारो वा इत् भवति अन्यद् अक्षरम् इत् न भवति किल सामान्यतः तत्र टित् कित् रूपेण लकाराणां विभागः क्रियते चेत् टकारः अकारादिक्रमेण गण्यते चेत् लट् लिट् लुट् अकारादिक्रमेण अ आ इ इति क्रमेण लाट् इति लकारो नास्ति अतः लट् लिट् लीट् इति नास्ति किञ्चित् अनन्तरं लुट् लृट् अनन्तरं लेट् ये इति एव आगच्छति अनन्तरं लोट् लौट् इति नास्ति तावदेव लेट् लोट् लोट् इति षष्ठः लकारः अनन्तरं लङ् लिङ् लिङ् अपि द्विविधः विधिलिङ् आशीर्लिङ् लुङ् लृङ् इति आहत्य एवं दशलकाराः इति गणना कर्तव्या तथा क्रियते चेत् पञ्चमः लकारः भवति लेट् लकारः पञ्चमलकारत्व अङ्गीकारात् विधायकत्वसम्भवः इति केचिद् आहुः तथा अनन्तरम् ऐन्द्रं दध्यमावास्यायाम् ऐन्द्रं पयोमावास्यायाम् इति वाक्यविहितौ सान्नाय्ययागौ द्वौ ऐन्द्रं पश्यतु ऐन्द्र नाम इन्द्रदेवता सम्बन्धी दधि कदा भवति अमावास्यायां नाम दर्शे अनन्तरं पुनः ऐन्द्रम् इन्द्रदेवता सम्बन्धी पयः नाम क्षीरं तद् अमावास्यायाम् इति वाक्यात् अनयोः द्वयोर्यागयोः सान्नाय्ययागौ इति नाम पयोयागः दधिपय सान्नायं दधिपयसि इति अस्ति तथा च सान्नाययागौ यदाग्नेय इति वाक्यविहितः आग्नेयः नाम यदाग्नेयवाक्ये अमावास्यायाञ्च पौर्णमास्याञ्च इति उक्तं किल तर्हि पौर्णमास्यामेव सः यागः इति न अमावास्यायामपि भवति तथा च अमावास्यायां त्रयः यागाः सम्पन्नाः के त्रयः आग्नेययागः ऐन्द्रदधियागः ऐन्द्रपयोयागः इति त्रयः यागाः अमावास्यायां प्रधानानि एते अमावास्यायां नाम दर्शपूर्णमासेष्टौ दर्शे प्रधानयागाः एते त्रयः एतेषां त्रयाणां नाम आग्नेय ऐन्द्रदधि ऐन्द्रपयोयागानां य एवं विद्वान् अमावास्यां यजते इति वाक्ये अमावास्याम् इति द्वितीया एकवचनान्तेन
समुदायरूपेण अनुवादः अत्रापि यथा पौर्णमास्यां समुदायरूपेण त्रयाणां प्रधानयागानाम् अनुवादः कृतः एकवचनान्तशब्देन तद्वत् अत्रापि एकवचनान्तेन अनुवादः क्रियते समुदायरूपेण इति। तेन वेदे यत्र दर्शशब्दः अमावास्या शब्दो वा श्रुतः तत्र यागसमुदायोपस्थितिः वेदे यत्र इति मास्तु तेन यत्र दर्शशब्देन अमावास्या शब्देन च दर्शपूर्णमासप्रकरणे एव न तु वेदे वेदे इति ब्राकेट् कर्तव्यं नापेक्षितं जातम् इदानीमेव विषयं प्रति आगच्छतु नाम प्रयोगविधौ उत्पत्त्यपूर्वकल्पना कथम् इति इदानीम् इतः परमेव वक्तव्यं पश्यतु त्रयः नाम एवं चिन्तयन्तु आग्नेययागः अग्निशोमीययागः उपांशुयागः पौर्णमास्यां पुनः आग्नेययागः ऐन्द्रदधियागः ऐन्द्रपयोयागः अमावास्यायाम् इति त्रयः इति षड्यागाः सन्ति त्रयाणाम् एकः समुदायः य एवं विद्वान् पौर्णमास्यां यजते इति पौर्णमासी प्रयोगे प्रधानयागाः एते त्रयाणाम् एकरूपेण अनुवादः कृतः पुनः एवं विद्वान् अमावास्यां यजते इत्यत्र अमावास्यायां एते त्रयः प्रधानयागाः एकवचनान्तेन अनुदिताः इति तेन पश्यतु त्रिकस्य अमावास्या पौर्णमासी शब्दाभ्यां त्रिकस्य नाम पौर्णमास्यायां प्रधानत्रयस्य पुनः अमावास्यायां प्रधानत्रयस्य पौर्णमासी अमावास्या शब्दाभ्यां समुदायरूपेण विद्वद्वाक्ये अनुवादस्य प्रयोजनं विद्वद्वाक्यं नाम एवं विद्वान् इति वाक्यद्वयं तत्र तस्मिन् वाक्यद्वये समुदायरूपेण किमर्थम् अनुवादः कर्तव्यः इति चेत् दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यादौ द्विवचन उपपत्तिः पश्यतु दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति अस्ति दर्शशब्देन पूर्णमासशब्देन च यागः उच्यते इति चेत् दर्शपूर्णमासाभ्याम् इति द्विवचनं वर्तते किमिति दर्शपूर्णमासाभ्यां रामाभ्याम् इति वदति रामेण रामाभ्यां तद्वत् दर्शपूर्णमासाभ्याम् इति द्विवचनं वर्तते किल द्विवचनं वर्तते इत्युक्तौ द्वयोः यागयोः एव स्वर्गः फलं वा न षण्णाम् अपि यागानां पौर्णमास्यां त्रयः प्रधानयागाः अमावास्यायां त्रयः प्रधानयागाः इति षण्णामपि प्रधानयागानां किमस्ति स्वर्गरूपफलसम्बन्धः वर्तते किन्तु द्विवचनेन वक्तव्यं तथा च दर्शसमुदायः पौर्णमास्यां समुदायः इति समुदायद्वयम् इत्युच्यते चेत् द्विवचनं सम्यक् भवति पश्यतु दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यादौ द्विवचनोपपत्तिः अन्यथा किं भवति षण्णाम् आग्नेयादीनां बहुत्वात् आग्नेयः अग्निशोमीयः इति बहु षड्यागाः वर्तन्ते तर्हि दर्शपूर्णमासैः इति बहुवचनं स्यात् इति मानान्तरेण प्राप्तस्य पुनश्रवणम् अनुवादः इदं पूर्वम् अस्माभिः पठितम् उद्देश्यत्वम् अनुवाद्यत्वम् इत्यादिकं किम् इति पूर्वमेव अस्माभिः पठितम् तथा च इदानीम् अग्रे पश्यामः तथा फलवदाग्नेयादिसन्निधौ आम्नातानि प्रयाज आज्यभाग अनुयाजादीनि प्रयाजः आज्यभागः अनुयाजः इति आग्नेयादि षड्यागाः वर्तन्ते किल ते षड्यागाः फलवन्तः नाम तेषां षण्णां यागानां फलं किम् इति ज्ञातं कथं ज्ञातं दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वचनेन आग्नेयादि षड्यागाः दर्शशब्देन पूर्णमासशब्देन च उच्यन्ते इति कृत्वा एतेषां षण्णां यागानां फलं किम् इति ज्ञातम् अतः एते षड्यागाः फलवन्तः फलवदाग्नेयादिसन्निधौ फलवन्तः ये आग्नेयादयः प्रधानयागाः तेषां यागानां सन्निधौ नाम समीपे
आम्नातानि विहितानि कानि प्रयाज आद्यभाग अनुयाजादीनि आदिशब्देन इतोपि स्पष्टकृत् इत्यादिकं स्वीकर्तव्यम् एतानि उक्तानि एवं स्थिते दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यस्य अयमर्थः कः अर्थः दर्शपूर्णमासाभ्यां समुदायाभ्यां परस्परसहिताभ्यां स्वर्गापूर्वं कुर्यात् इति अर्थः भवति एतद् आश्रित्य अग्रे पठामः श्वः पठामः एतावत्पर्यन्तं किं सञ्जातम् इत्युक्तौ दर्शपूर्णमासप्रकरणे 6 प्रधानयागाः सन्ति षण्णामपि प्रधानयागानां समुदायरूपेण द्विवचनं नाम समुदायरूपेण एकवचनान्तेन अनुवादः कृतः तत्र प्रयोजनं द्विवचनान्तशब्देन षण्णां फलसम्बन्धः सम्प्राप्तः इतः परं ये समुदायेन च परमापूर्व उत्पत्तिः कर्तव्या ततः प्राक् समुदायापूर्वम् इति किञ्चित् अपूर्वम् उत्पद्यते इति इतः परं वक्तव्यं तद्विषये वयं श्वः पठामः कथम् इति अपूर्वकल्पनाप्रकरणे एव वयं भवामः इतोपि दिनत्रयात् पाठत्रयं सञ्जातम् अपूर्वकल्पनासन्दर्भे भवामः श्वः पश्यामः तत्र किञ्चित् स्पष्टता भविष्यति मङ्गलश्लोकः सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरून् अधिगतार्थांश्च निरन्तरमहं भजे